नारायणाय प्रार्थना। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् उत्तमं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता गिरः पुंसां विमलैः शब्दवारिभिः समस्याज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। ओम नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्या संप्रदाय प्रवर्तकेभ्यो मुनिभ्यो महद्भ्यो गुरुभ्यः। We have been discussing in the last class the explanation regarding 8361 Sutram. Tatra एतद् नियमसूत्रम् इति उक्तम्। कस्य नियमः इति प्रश्नः। एतद् नियमसूत्रं यदि स्यात् तर्हि एवकरणं तस्य किं प्रयोजनं सूत्रे। एवकरणम् अकृत्वा एव नियमसूत्रस्य सूचना कर्तुं शक्यते। एवम् एवकरणं किमर्थं कृतम् इति आशंका भवति एव। तत्र इदं समाधानम्। नियमः कीदृशः अत्र सनिपरे सुधातु निजन्तधातुषु एव इति अर्थो वा अथवा सुधातुः निजन्तधातवः सनिपरे एव इति अर्थो वा इति प्रश्नः। द्वितीय अर्थः यः उक्तः मया तद् अनर्थकम्। तेन किं भवति? शुद्धरूपस्य अनर्थकं भवति। उदाहरणार्थं सनिपरे एव तु नियन्तधातूनां तत्र अभ्यासात् परस्य अभ्यासस्य इन्कोः परस्य सकारस्य सकारादेशो भवति इति अर्थः यदि भवेत् तर्हि तुष्टाव इति साधुरूपं न सिद्ध्यत्येव। We will just go into details. स्तु धातुः स्तु प्लस नल लिट् प्रथम पुरुष एकवचनं द्वित्वं स्तु स्तु नल। अत्र अभ्यासः स्तु इति चर्पूर्वाः खयः इति खै तकारः एव तिष्ठति। अत्र तकारस्य लोपो भवति। सो इट बिकम्स टु। देन टु टु नल। नल इति वृद्धिकारणात् तौ प्लस नल भवति। तौ प्लस आवादेशः ताव। सो तु ताव इति स्थिते अत्र सकारस्य सकारः तुस्ताव। एतद् रूपं न भवति यतः अत्र प्रभूत सन् इति नास्ति इति। तुस्ताव इति नली रूपम् इति सत्वं भवत्येव अत्र। Another example will be given. सिच् धातुः तस्मात् नल द्वित्वं सिच् सिच् नल। देन अभ्यासस्य कार्यं फलादिशेषः सि सिच् प्लस् नल। अत्र गुणः सिसेच इति भवति। अत्र अभ्यासाद् इकार उत्तरस्य सकारस्य तत्त्वं भवति सिसेच इति। अत्रापि प्रभूत सन् नास्ति इति आदेशप्रत्यययोः इति आदेशविषयक सकारस्य एव सकारः। Then another question arises here. Atra
कः विनतेः अनुरोधः इति प्रश्नः कृतः व्याख्यायाम्। वाट् इस् विनतं? विनतं नाम सत्व नत्वयोः पूर्वाचार्य संज्ञा। अनुरोधः इत्युक्ते प्रयोजनम् इत्यर्थः। अत्र विनतस्य प्रयोजनं किम् इति प्रश्नः। प्रयोजनम् एतद् भवति, अविनते नियमो मा भूत् इति। अविनतं नाम अविद्यमानसत्वं यत्र। सनि इति उच्यमाने सन्मात्रे नियमः स्यात्। तत्र यथा सभूते सनि अन्यधातोः अभ्यासात् मूर्धन्यो न भवति इति नियमः कृतः, एवं असत्वभूते अपि न स्यात्। तस्मात् असत्वभूते नियमो मा भूत् इति एवमर्थम् अत्र विनतस्य ग्रहणम्। उदाहरणम् उच्यते। स्वप् इति धातुः, स्वप् शये इति धातुः स्वपेः सन् प्रत्ययः। रुद विद मुष ग्रहि स्वपि प्रच्छ संश्च इति 1 to 8 सूत्रेण सन् प्रत्ययस्य कित्वं भवति। अत्र स्वप् धातोः कित्वात् सम्प्रसारणं भवति। क्वचि स्वपि यजादीनाम् इति 6:1:15 सूत्रेण। अत्र यजादिषु स्वप् इति वर्तते। सो प्रथमं सम्प्रसारणं करणीयम्, अनन्तरं द्वित्वं करणीयम्। सुप् सुप् सम्प्रसारणे कृते स्वप् सुप् भवति। सुप् सुप् स इति तन्नन्त धातुः भवति। हलादिशेषः सु। सुप् स चप् एंड टिप् सुप्सति सुसुप्सति इति रूपं भवति। प्रकृतसूत्रेण नियमे, प्रकृतसूत्रस्य नियमेन प्रभूतः सनि इत्यत्र नास्ति इति कारणतः अभ्यासबुकारस्य परस्य आदेशविषयकः सकारस्य मूर्धन्यः न भवति, किन्तु केवल इण्कोः उत्तरस्य आदेशविषयकस्य तत्त्वं भवति एव। then it becomes सुषुप्सति, स्वप्तुमिच्छति इत्यर्थः। अत्र पुनः एकः प्रश्नः, सानुबन्धे प्रयोजनं किम्? सशब्दमात्रे यथा नियमः न स्यात् तथा सानुबन्धः कृतः। उदाहरणं, सूत्रे अस्मिन् सन्निति सत्त्वसहितशब्दस्य ग्रहणेन किं प्रयोजनं स्यात् इति आशंका। यत्र सन्प्रत्ययस्य सत्त्वं न भवति एषः नियमः न प्रवर्तेत इत्यर्थम् एषः सत्त्वभूतस्य सन् इति उक्तम्। उपर्युक्त उदाहरणे सुषुप्सति इत्यत्र सन् सत्त्वसहितं न, तत्र नियमः न प्रवर्तते इति उकारात् परस्य सु इति उकारः, उकारात् परस्य तत्त्वकरणं न निषिध्यते, सुषुप्सति इति रूपं भवति। अनदर एग्जाम्पल, वेदमन्त्रस्य उदाहरणं, सुषुपिष सुषुपिष इन्द्रम् इति वेदमन्त्रे सशब्दमात्रे नियमः न प्रवर्तितः। स्वप् प्लस् लिट् अत्र छन्दसि व्यत्ययेन वेदभाषायाम् एतद् आत्मनेपदम्। थास् मध्यमपुरुषे एकवचनं थास्, थासस्से असंयोगात् लिट् कित् इति कित्वं, तेन त्वच्यादिसूत्रेण सम्प्रसारणं भवति। क्रादिनियमात् इट्
मध्यम पुरुष एकवचने द्विर्वचनं प्रत्यय सकारस्य मूर्धन्यः इंद्र शब्दे परतः अयादेशः भवति लोपस्याकल्यस्य इति यकार लोपः भवति तो सुषुपिष इंद्रम इति स्थिते इह निरनुबंधके नियम अभावात् अभ्यासात् मूर्धन्यो भवत्येव. In detail we will take up the prakriya of this madhyama purusha ekavachanam. Swappu plus thas se, swappu plus se idagama sahitah, swappu plus ishe atra sup plus atra samprasaranam ditvam sup ishe सुषुपिषे इति रूपं भवति. सुषुपिषे इंद्र अत्र एकारात् इकारे परे अयादेशः. सुषुपि सुषुपि सुषुपिषय इंद्र यकार लोपः लोपस्याकल्यस्य सुषुपिष इंद्र. So this is the example. अभ्यासात् इति किमर्थम् उक्तम् अत्र? सूत्रे अभ्यासात् यत्र प्राप्तः सकारस्य सकारादेशः तत्रैव नियमो यथा स्यात्. धातोः या प्राप्तिः तस्याः नियमो मा भूत् इत्येवमर्थम्. उच्यते प्रतिपूर्वात् प्रति उपसर्गपूर्वात् इण् धातोः इण् गतौ इति धातोः सन प्रत्यय प्रति इति उपसर्गे इकारः वर्तते. अत्र इणः सन् द्वित्वं भवति. प्रति प्लस इष् इति स्थिते अत्र इष् इत्यस्य द्वित्वं प्रति इष् इष् प्रतीशिष् इति रूपं भवति. तस्मात् स्यप् एण्ड् डिप् प्रतीशिषति इति रूपं भवति. अत्र धातोः प्राप्तिः अत्र इ इति धातोः अनन्तरं सकारः अस्य इकारात् परस्य सकारत्वेन आदेशप्रत्यययोः इति अत्र सकारः. So this sakara is not because of abhyasa but because of the dhatu. अत्र प्रतिषेधः न भवति. प्रतिशिषति इति रूपं भवति. Another example of the same kind, अधिपूर्वक इक् तस्मात् सन् अधि इ इडागम सहित सन् अधि इष्. अत्र इष् इष् इति द्वित्वम्. अधि उपसर्गः इष् इष् प्लस शप् प्लस टिप्. अत्र अधि अभ्यासस्य हलादिशेषत्वम् इ भवति. अधि अधि प्लस इ अधि अधिशिषति इति रूपं भवति. Now we will go to the next सूत्रम् 6362. स स्वीदि स्वदि सहीनां च न्यन्तानां तनि अभ्यासात् सह. अत्र अभ्यासात् सह सह इति नास्ति. सह सह एव. स स्वीदि स्वदि सहीनां च इति सूत्रम्. अत्र धातुत्रयम् उक्तम्. स्विदि इति धातुः, स्वदि इति धातुः, सह इति धातुः. त्रिषु धातुषु न्यन्तानां तणि अभ्यासात् सकारस्य सकारः एव भवति इत्यर्थः. वृत्ति एवं लिख्यते. स्विदि स्वदि सहि इत्येतेषां न्यन्तानां सनि सबूते परतः अभ्यासादुत्तरस्य
सकारस्य सकारादेशो भवति इति। सकारस्य सकारः पूर्वसूत्रेषु सकारस्य सकारः आसीत्, इदानीं सकारस्य सकारादेशः एव। उदाहरणम् उच्यते, प्रथमं स्विदि धातोः निस्विदा इति धातुपाठः गात्रप्रक्षरणे इत्यर्थे, स्वेटिंग इत्यर्थः। विवादिगणः परस्मैपदी स्विद्यति इति लट् रूपं भवति। अस्मात् निच् स्विद् प्लस इ गुणः स्वेदि इति भवति। ण्यन्तधातोः परे इडागम सहित सन् स्वेदि प्लस इ स स्वेदि प्लस इ इति स्थिते अत्र गुणः स्वेदे इति भवति, अयादेशो भवति। स्वेदयिष् इति भवति। द्वित्वं स्वेदयिष् इत्यस्य स्वेद इति तस्य द्वित्वं स्वेद स्वेदयिष्। एतत् स्विद् इत्यस्य स्वेदिति नौकृतं कार्यं, नौकृतं कार्यं स्थानिवद् भवति इति परिभाषया 1158 सूत्रेण स्वेद इति स्थानिवद् भूत्वा स्विद् इति भवति। तेन स्विद् स्वेद, the abhyas of sweda will become swid, and then swedayish. अभ्यासस्य हलादिशेषत्वं सि सि स्वेदयिष्। अभ्यासस्य इकारादनन्तरस्य सकारस्य प्रकृतसूत्रेण सकारः एव भवति आदेशः। So it becomes sisvedayisati. What is the meaning of this sisvedayisati? Because the nyantam krutam and then san pratyaya krutah. He wishes to make the other sweat. Second dhatu is swada. Swada, swarda, aswadane iti dhatu patah. Tasting ityartha. Vadigana atmanepadam swadate iti latrupam. That swada dhatoho nichi pratyayah. So सकारस्य आदेश प्रत्ययोः इति सकारस्य सकारः स्वद् प्लस इ गुणः स्वादि स्वादि तस्मात् इडागम सहित सकारः सन् स्वादि प्लस इस् अत्र गुणः स्वादे इस् अयादेशः स्वादयिष्। अत्र स्वादयिष् इति सन्नन्त धातुः। अत्र द्वित्वं स्वाद् स्वादयिष्। अत्रापि नौकृतं कार्यं स्वद् इत्यस्य स्वाद् इति वृद्धिः नौकृतं कार्यमिति अत्रापि स्थानिवद् भवति इति परिभाषया स्वाद् इति अभ्यासः स्वद् भवति। स्वद् स्वादयिष् इति स्थिते नौकृतं कार्यं स्थानिवद् भवति इति परिभाषया स्वद् अभवत्। स्वद् स्वादयिष् इति स्थिते अभ्यासस्य हलादिशेषत्वं सा इत्वं सनि सनि इति निमित्तात् इत्वं सि सि स्वद् becomes सि अभ्यासः सि स्वादयिष् तस्मात् सेप् एंड डिप् स्वादयिष् प्लस आ ति प्रकृतसूत्रेण अभ्यासाद् उत्तरस्य अभ्यास निमित्तात् इकारात् उत्तरस्य सकारस्य सकारः एव भवति आदेशः। So it becomes siswadayisati. What is the meaning? Wishes to make the other taste something. The third dhatu is saha marshane. Vadi dhatu atmanepadam sahate iti rupam. Saha tasmat nichi. It becomes saha plus e
वृद्धिः साहि भवति। साहि प्लस इडागम सहित सन् वृद्धि साहि इति गुणः साहे प्लस इष् साह इष् इति सन्नन्त धातुः तत्र द्वित्वं साह साह इष् हलादिशेषत्वं सा तस्य द्वित्वं तिसाह ईषति इति रूपं भवति। तिसाह ईषति विशेष टू मेक द अदर टॉलरेंट। अत्र सकारस्य सकारवचनं मूर्धन्य निवृत्त्यर्थं पूर्वसूत्रे अभ्यासाद् उत्तरस्य सकारस्य सः इति उक्तत्वात् अत्र सकारस्य सकारवचनं तद् मूर्धन्य सकारस्य निवृत्त्यर्थमेव। Now we will go to the next sutra. Prak sitad ad vyavayepi inkoho sakarasya murdhanyah iti anuvartate. Atra prak sitat iti uttam. Sandhi vibhaka kriyate. Prak sitad at vyavaye api. Prak sitad. What is the meaning of this prak sitat? Sita purvat ityartha. Atra 8370 sutre pari ni vibhya deva sita saya shivu saha tut tu swanjam iti 8370 sutram. Sutram vachyate anantaram prak sita इत्युक्तत्वात् अस्मिन् सूत्रे प्राक् स्थित संशब्दनात् यानित ऊर्ध्वम् अनुक्रमिष्यामः तत्र अडव्यवाये अपि मूर्धन्यो भवति इति एतद् वेदितव्यम्। अपि शब्दात् अनडव्यवाये अपि अत्र अडव्यवायः व्यवाय मीन्स् अन्तरायः अड् अट् इति दिस् रिफर्स् टु दि अट् आगमः before lung, lung and ring. Aladi dhatunam langi, lungi, ringi cha adagamo bhavati. That adagama is here referred. So here aduvyavaye murdhanyo bhavati iti nutana vishayah. Atra api iti uktatvat अपि शब्दात् अनडव्यवाये अपि मूर्धन्यादेशो भवति। इदानीम् उदाहरणेषु 65 सूत्रे उपसर्गात् सुनोति सुवति स्यति स्तौति शोभति था तेनय तेध सिच संज वंजाम इति सूत्रम् अत्र 65 सूत्रं सकारस्य मूर्धन्यादेशो भवति इति अनुवर्तते। अत्र स्था सेनय सेध सिच इत्यादि। So these are the dhatus sunoti suvati syati sauti शोभति था सेनय सेध सिच संज स्वंज इति धातवः। एतेषां धातूनाम् उपसर्गात् निमित्तात् इण्कोः अत्र सकारस्य सकारादेशो भवति इति अर्थः। अत्र एते धातवः अस्माकम् उदाहरणार्थम् एकमेव स्वीक्रियते। प्रथमधातुः स्वीक्रियते सुनोति इति। अभिपूर्वक उपसर्गात् इति उपसर्गे इकारः स्यादेव। उदाहरणार्थम् अभिपूर्वक सु अभिषवे सु इति स्वादिः उभयपदी सुनोति सुनुते इति रूपं भवति। अत्र सुनोति इति अत्र धातु निर्देशः कृतः। that is nothing but सु अभिषवे। अभिपूर्वक सु इति अभिसुनोति इति लट् रूपम्। अत्र
अभि इति उपसर्गात् इकारः, इकारात् परस्य सकारः सकारो भवति। अभिशृणोति इति रूपं भवति। अत्र another additional karyam is, because sakara is becoming sakara, tasmad uttarasya nakarasya nakaro bhavati. Prasabhyam nona samana pade iti. So that becomes no, becomes no. Abhishunoti. Another upasarga we will take where the nimittam exists, that is ikara. Paripurvaka su. Atra api परिशृणोति इति स्थिते सकारस्य सकारः नकारस्य नकारः परिशृणोति। विपूर्वक सु, वि is also उपसर्ग having that निमित्तम in इकारः। विपूर्वक सु अत्रापि विशृणोति इति स्थिते सकारस्य सकारादेशः प्रकृतसूत्रेण दशाभ्यां नोण समान पदे इति नकारस्य नकारः विशृणोति इति रूपं भवति। देन निपूर्वक सु एवमेव प्रक्रिया निशृणोति इति स्थिते सकारस्य सकारः नकारस्य नकारः निशृणोति इति रूपं भवति। अत्र अडव्यवाये अपि भवति सकारस्य सकारः इति निरूपणीयं भवति। अड् व्यवायार्थं लङ् लुङ् रङ् तु यत्किमपि स्वीकरणीयम्। उदाहरणार्थम् अभि, अभि इति उपसर्गात् सु इति धातोः लङ् प्रथमपुरुष एकवचनम् अडागमः अट् सु नु नु इति विकरणं त इतश्च इति ति इत्यस्य विकार लोपे त अभि प्लस अट् सु नु त। अत्र अड् व्यवायो अभि इति उपसर्गः, तत्र सकारस्य सकारादेशस्य निमित्तम् इकारः वर्तते, तस्मादनन्तरं न वर्तते सकारः धातोः। अट् इति मध्ये अन्तरायो अस्ति। अड् व्यवाये अपि भवति इति उक्तत्वात् सूत्रे अभि आ सु नु त इत्यत्र अत्र नु इति नो भवति टिप् निमित्तेन अभि अभि प्लस आ अभ्य अभ्यशृणोत् इति रूपं भवति। सकारस्य सकारादेशः नकारस्य नकारादेशः अभ्यशृणोत्। एवमेव परिपूर्वक लङ् प्रथमपुरुष एकवचने शृणोते परि अट् सु नु त परि प्लस आ पर्य पर्यशृणोत् इति रूपम्। विपूर्वक सु तस्मात् लङ् प्रथमपुरुष एकवचनं वि आ प्लस सु नु त वि आ या यशृणोत् इति रूपं भवति। निपूर्वक सु लङ् प्रथमपुरुष एकवचनं न्यशृणोत् इति रूपं भवति। नौ वी गो टू द नेक्स्ट सूत्रम 8364। आदिषु अभ्यासेन च अभ्यासस्य प्राक्सितात् इति पूर्वस्मात् सूत्रात् अनुवर्तते। सः सः इति उपाधिकारः। अत्र स्थादिषु इति उक्तं। स्थादि स्थादिषु अन्ते स्थायि प्लस आदिषु इति। अत्र पूर्वसूत्रे उपसर्गात् नो दिस् इस् आल्सो अनंतर सूत्रमेव। उपसर्गात् सुनोति सुवति च्यति स्तौति स्तोभति सा सेनय सेध सिचि संज स्पञ्जाम् इति 65 सूत्रे यद् ये धातवः उक्ताः तत्र सा सादिषु इति उक्तत्वेन सा इति अनन्तरं सा सेनय सेध इति त्रयाणां धातूनाम् अत्र
स्थादिषु इति उक्तम् अस्मिन् सूत्रे। सो स्था सेनय सेध इति स्थादयः। तेषु स्थादिषु प्राक्सित संशब्दनात् अभ्यासेन व्यवाये मूर्धन्यो भवति। अभ्यास सकारस्यापि भवति सकारः इति एवं वेदितव्यम्। अत्र द्विसूत्र अर्थो भवति। कथम् अभ्यासेन व्यवाये मूर्धन्यः भवति इति अभ्यास सकारस्यापि मूर्धन्यः भवति इति वेदितव्यम्। So now we will take up some examples. Examples we have to take from sa, senaya and sedha. अभ्यासेन व्यवाये उदाहरणम्। परि इति उपसर्ग, तस्मात् स्था गति निवृत्तौ वादिगणः परस्मैपदी सा इत्यस्य तिष्ठादेशः तिष्ठति। लिटि रूपं पश्यामः। प्रथमपुरुष एकवचने परिपूर्वक था था नल। अत्र आत औ नलः इति 7134 सूत्रेण आकारान्तस्य धातोः नलः औ इति आदेशो भवति। था इति धातुः आकारान्त धातुः। सो नल इत्यस्य औ आदेशः। सो दिस बिकम्स परि उपसर्ग था था वित्वम् औ नल इत्यस्य औ आदेशः। अभ्यासस्य कार्याणि चर्पूर्वाः खयः इति अत्र सकारः सा इत्यस्य अभ्यासस्य सकारः लुप्यते, सकारः शिष्यते, कै शिष्यते सकारः। सो अत्र ह्रस्वः थ भवति। अभ्यासे चर्च इति जस्त्वं भवति त इति। अत्र चर्त्वं भवति जस्त्वं and then चर्त्वं। So ta. So pari ta, the abhyasa will become ta because of abhyasa karyani. Pari ta thau. अत्र इ इत्यस्य स इत्यस्य मध्ये ता इति अभ्यासेन व्यवायः वर्तते। प्रकृतसूत्रेण अभ्यासेन व्यवाये अपि मूर्धन्यादेशो भवति इति उक्तत्वात् परितस्थौ इति सकारस्य सकारो भवति परितस्थौ इति। सुत्वेन सकारस्य ठकारः परितस्थौ इति रूपं भवति। Now we will take up the second dhatu in the adishu. Senaya abhiyati ityarthe. Abhiyati means akramati. He goes on war with him, with his army ityartha. Senaya abhiyati ityarthe. Satyapapasha rupa veena tula loka sena loma tvacha varma varna Turna Turadibhyo Nichi iti 3125 Sutrena Nichi Prachayah. So Senaya iti Nijanta Dhatuhu. Esha Dhatuhu Sakarena Upadese Nanirdishtaha. Because this is a Nijanta Dhatuhu, this is not indexed in the Dhatu Patha. Tasyapi Sutrasya Buddhi अभिपूर्वक सेनय धातोः सन्न अभिसेनय प्लस इडागम सहित सन्न अभिसेनय इष। अत्र सेनय इति तस्य द्वित्वं भवति। अभिसेन अभिसेनय सेनयिष। अभ्यास कार्याणि से तिष्ठ्यते अभिसे सेनयिष। अत्र अभि इति इकार निमित्तं वर्तते। अत्र अभ्यासस्य सकारस्य तत्वाय अभिषे अभि से इत्यस्य
अभिसे इति अत्र इत्वं भवति, अभिषि भवति, अभिषि सकारस्य सत्वम्, अभिषि शेन ईशति, अभिशिषेण अभिशिषेण ईशति इति रूपं भवति। यथा पूर्वसूत्रेषु उदाहरणेषु अत्रापि नौकृतकार्यं स्थानिवत्वं भवति। इष्टवद्भावात् टिलोपः भवति सन्, सन् पूर्ववद् इडागमः। सेना इत्यत्र टी आ तस्य लोपः, परिशिषेण ईशति इति रूपं फैनल रूपं भवति। परितः सेनया अभियातुम् इच्छति इत्यर्थः। Wishes to surround from all sides with his army इत्यर्थः। Then this सूत्रस्य प्रयोजनम् अवर्णान्त अभ्यासार्थं च भवति। अवर्णान्त अभ्यासात् अपि व्यभावे अपि सकारस्य सकारो भवति इति तदर्थम् अपि। So तेन अभिपूर्वक स्थाधातोः अभि स्थाधातोः तस्थौ इति रूपम्। अभि तस्थौ अत्र अभि इति इकारः, अभ्यासे निमित्तः इकारः, अनन्तरं धातुः था इति, मध्ये व्यवायः ता इति वर्तते। अवर्णान्त अभ्यासः, अवर्णान्त अभ्यासार्थमपि सकारस्य सकारत्वम् इति अभिदष्टौ इति रूपं भवति। देन् दिस् सूत्रस्य प्रयोजनं सणि प्रतिषेधार्थं च इतः पूर्वसूत्रात्। स्तौतिन्योरेव इति नियमेन यत् प्रतिषिद्धं तद् व्यावर्तितं तद् सणि यथा स्यात् इत्येवमर्थं च। तत् प्रतिषिद्धं सत्वं प्रतिषिद्धं तत्र अभिपूर्वक सिच् धातुः, अभिपूर्वक सिच् धातोः सिच् सिच् प्लस् स तन्नन्ते। अत्र अभि इति उपसर्गः, सिच् इति अभ्यासः, हलादिशेषत्वं सि इति भवति। देन् दट् सकारस्य अभ्यासस्य सकारस्य सकारादेशो भवति, अभिश्री इति भवति। धातोः सिच् इत्यस्य अपि सकारस्य सकारादेशो भवति, सिच् इति भवति। सिच् प्लस् स क्योः कुः झलि इति सूत्रेण अत्र चकारस्य सुत्वम् अभिषिक् अभिषिक् स इति भवति। एंड देन ककारात् परस्य सकारस्य सत्वम् इनको इति अभिशिशिक्ष इति भवति। तस्मात् सेप् एंड टिप् अभिशिशिक्षति इति रूपम्। एवमेव परिपूर्वात् सिच् धातोरपि परिशिशिक्षति। What does it mean? Sic means sprinkling water. Wishes to sprinkle water all around. इति अभि इत्यस्य all around इत्यर्थः, wishes to sprinkle water all around. परि इत्यस्य from outside इत्यर्थः, wishes to sprinkle water from front side इत्यर्थः, wishes to sprinkle water from front side. अभिमुखम्. So अभ्यासस्य इति वचनम् अत्र नियमार्थम्। आदिषु एव अभ्याससकारस्य मूर्धन्यो भवति इति नियमः, न अन्यत्र इति. We'll take up an example. We'll take up सादि भिन्न धातुः स्वीकुर्मः उदाहरणार्थम्। अभिपूर्वक सु प्रेरणे अदादिगणः आत्मनेपदं सूते इति रूपम्। अभि एतद् सोपदेश धातुः, सो आदेश प्रत्ययोः इति सु भवति, सकारो भवति। अभिसु तस्मात् सन् प्रत्ययः। अत्र सन् इत्यस्य सत्वं न भवति। अभिसु सु स, then it becomes अभिसुषुषति
सु इति धातुः स्थादिषु न परिगणितम् इति अभ्याससकारस्य सत्वं च अभ्यासेन व्यवाये सकारस्य च सत्वं च न भवतः. So it becomes abhi susuhrati. Another example, sadi bhinna, sadi su bhinna dhato so antakarmani. Antakarmani means ending. Divadigana parasmaipadi syati iti rupam. Abhipurvaka so antakarmani iti dhato अभी सो प्लस सम प्लस शप प्लस सिप अत्र आदेश उपदेशे इति सो इत्यस्य आत्वं भवति सा भवति तेन अभिशिषासति इति रूपं भवति. Now we will go to the next sutram which has been referred earlier. 8365 उपसर्गात् पुनोति सुवति स्यति तौति शोभति सा तेनय तेध सिच संज स्वंजाम इति सूत्रम्. उपसर्गात् पुनोति सुवति स्यति स्तौति शोभति सा तेनय तेध सिच संज स्वंज इति नव धातवः. मूर्धन्यः सकारस्य मूर्धन्यः इति अनुवर्तते. वृत्ति उपसर्गस्थात् निमित्तात् उत्तरस्य पुनोति सुवति स्यति स्तौति शोभति सा तेनय तेध सिच संज स्वंज इति एतेषां धातूनां सकारस्य मूर्धन्यादेशो भवति इति वृत्तिः. Now we will take up all the dhatus one by one. Sunoti dhatuः. Su abhisave इति धातुः स्वादिगणस्थ धातुः स्वीक्रियते. अभिपूर्वक पुनोति अभिपुनोति इति स्थिते अत्र उपसर्गात् निमित्तात् इकारात् परस्य सकारस्य तत्वम्. अभिशुनोति अत्र रसाभ्यां नोण समानपदे इति सकारादनन्तरम् अत्र नकारस्य नत्वं. परिशुनोति अभिशुनोति एवमेव परि इत्यस्यापि परिशुनोति. अडव्यवाये अपि सकारस्य मूर्धन्यादेशो भवति इति उदाहर्तव्यम्. अभि सु इति धातोः लङ् लकारः अडागमः अट् पुनोत् इति रूपं भवति. अभि प्लस अट् पुनोत् अभ्यसुनोत् इति रूपं भवति लङ् रूपं. परिपूर्वकः पर्यसुनोत् इति लङ् रूपम्. अडागम व्यवायेपि सकारस्य सकारः. सुवति इति धातुः सुप्रेरणे उदादि धातुः परस्मैपदी सुवति इति रूपं. तस्यैव ग्रहणम् अत्र सुवति इति शब् शविकरण निर्देशात् तस्यैव ग्रहणम्. निरनुबंधक ग्रहणे न सानुबंधकस्य इति न्यायात्. तो सुवति इति सुदादिगणस्य धातोः उदाहरणार्थं स्वीकुर्मः. अभि प्लस सुवति अत्र अभि इति इकारः वर्तते. अत्र सकारस्य मूर्धन्यादेश निमित्तं तस्मात् सकारस्य सकारः अभिशुवति इति रूपं भवति. एवमेव परि इति इकारान्त उपसर्ग परिशुवति इति रूपं भवति. अड् व्यवाये अपि भवति.
अभि प्लस अशुवत् लंग रूपम अभ्यसुवत् परि प्लस अशुवत् पर्यसुवत् इति रूपम. Then the third dhatu syati. So antakarmani iti dhatu divadihi parasmaipadi syati iti. Atra abhi tasu syati iti sthite atra sakarasya उपसर्गे निमित्तात् इकारात् सकारस्य सकारादेशः अभिष्यति परि इत्यस्यापि परिष्यति अडव्यवाये अपि भवति. अभि प्लस अट् प्लस स्यत् इति रूपम्. अभि प्लस अट् प्लस स्यति अडव्यवाये अपि उपसर्ग निमित्त इकारात् सकारस्य सकारादेशः अभ्यस्यत् इति रूपम्. परिपूर्वक स्यत् धातोः पर्यस्यत् इति रूपम्. Then the fourth dhatu stauti. This is a stu stutau iti adadi dhatu ubhayapadi stauti iti lat roopam stute iti atmanepadi abhi plus stauti iti sthite abhi iti upasarge nimittat ikarat stauti ityasya sakarasya sakaradeshah. Then because of sakara sutvena sakaro bhavati abhistauti iti rupam bhavati paristauti. Advyavaye abhi plus ashtaut iti rupam abhyastaut अथवा paripurvaka paryastaut. The fifth dhatu mentioned in the sutra is sobhati. Atra सोपदेश धातुः शुभ स्तंभे इति धातु पाठः. वादिगणः उभयपदी शोभति शोभते इति रूपद्वयं भवति. अभिपूर्वक शोभते इति आत्मनेपदी धातुः. अभिपूर्वक शोभते इत्यस्य उपसर्गे निमित्तात् इकारात् सकारस्य सकारादेशो देशः भवति. अभिष्टोभते इति रूपं भवति. परिष्टोभते इति परिपूर्वक स्तोभति धातोः परिष्टोभते. अड्व्यवायेऽपि भवति. अभि प्लस अष्टोभत अभ्यष्टोभत परि प्लस अष्टोभत पर्यष्टोभत. Then the sixth dhatu stha iti dhatu gati nivruttau. Atra stha ityasya tishtadeshah lati tishtati iti rupam bhavati parasmaipadi. Abhipurvaka stha dhatu tasmat rut sya plus ti. Atra सकारस्य आदेश प्रत्ययो इति सकारो भवति. प्रकृत सूत्रात् उपसर्ग निमित्तस्य इकारात् परस्य सकारस्य सकारः. सो अभिष्टास्यति इति रूपं भवति. अत्र अभिष्टा when sakara is made sakara then स्तुत्वं भवति. अभिष्टाभयति अभिष्टास्यति इति रूपं भवति. परिपूर्वक स्था धातोः परिष्ठास्यति. अड्व्यवाये अपि अभि प्लस अट् प्लस स्थात् अभ्यष्ठात् स्था प्लस लुङ् पर्यष्ठात्. अत्रापि स्था प्लस लुङ्. Another example with stha dhatu lit. Stha plus stha. सा इत्यस्य अभ्यासकार्यं चर्पूर्वः खयः इति. सकारः शिष्यते थकारः शिष्यते तस्य चर्त्वं व्यस्त्वं चर्त्वं च सकारः. So that becomes सा प्लस लिटि अभिपूर्वकः अभितष्ठौ इति रूपं भवति. परितष्ठौ
सेनय धातुः पूर्वमुक्तं निजन्त धातुः अभिषेणयति परिषेणयति इति रूपद्वयं भवति। अभिपूर्वक सेनयति इति रूप सेनयति इत्यस्य अभि इति अत्र उपसर्गनिमित्ते उपसर्गे निमित्त इकारः वर्तते। तस्मात् सकारस्य सकारे कृते अभिषेणयति परिषेणयति। अड्व्यवाये अभ्यसेणयत् पर्यसेणयत् तस्यैव धातोः सन् प्रत्ययेन सेनय इति तस्मात् सन् प्रत्ययः विडागम सहित सन् तो शिषे शिषेणयिषति इति रूपं भवति। सन् प्रत्ययस्य रूपम् अभिपूर्वकम् अभिपूर्वकात् सकारस्य सकारे कृते अभिशिषेणयिषति इति भवति। अभिपूर्वक सेनय धातोः परिपूर्वक सेनय धातोः परिशिषेणयिषति। Then we will take up the eighth dhatu, sedha dhatuः। अत्र सिधु गत्यामिति वादि धातोः ग्रहणं भवति। Because it is चप्यकरणेन अत्र निर्दिष्टमिति। अभिपूर्वक सेध धातोः लट्लकारे प्रथमपुरुष एकवचने अभिसेधति इति स्थिते अत्र अभि इति उपसर्गे इकारः वर्तते। तस्मात् अनन्तर सकारस्य सकारे कृते अभिषेधति इति रूपं भवति। परिषेधति इति परिपूर्वकस्य। अड्व्यवाये अपि अभ्यसेधत् पर्यसेधत् इति रूपद्वयम्। सिच्चि इति तस्मात् धातोः नैन्थ धातु मेन्शन्ड इन द सूत्र। अभि अत्र सिच्चित्यस्य से मुचादीनाम् इति 7159 सूत्रेण नुमागमो भवति। So सिच् becomes सिञ्च। अभिषिञ्चति अभिपूर्वक सिञ्च धातोः अभिषिञ्चति परिषिञ्चति। अड्व्यवायेऽपि भवति अभ्यसिञ्चत् पर्यसिञ्चत्। सनि सनि अपि उदाहरणम्। अभिपूर्वक सिच् धातोः सनि अभि सिच् सिच् प्लस स प्लस ति अभिषिष्यति इति रूपं भवति। परिपूर्वकश्च परिषिष्यति। अत्र प्रथमसकारः सकारस्य सकारादेशः अनन्तरम् अत्र इकारो वर्तते इति कृत्वा अनन्तर सकारस्यापि सकारो भवति। परिशिशिष्यति इति रूपं भवति। देन् संज संगे इति धातुः आलिङ्गन आलिङ्गनकरणम् इत्यर्थः वादिगणः परस्मैपदी सजति इति रूपम्। अभिपूर्वक सजति धातोः लट्लकारे अभिसजति इति स्थिते अभि इति इकारः अभ्यासनिमित्तस्य इकारात् सकारस्य सकारादेशः अभिषिजति। परिपूर्वक परिसजति अभिसजति परिसजति। अत्र दंश संज स्वञ्जां शपि इति सूत्रेण 6465 सूत्रेण नकारलोपो भवति। So it becomes संज becomes सज अभिसजति परिसजति। Then अड्व्यवाये अभ्यसजत् पर्यसजत् इति रूपम्। Then the final dhatu in the sutra swanji dhatuः स्wanji परिस्वङ्गे। अत्रापि आलिङ्गनम् इत्येव अर्थः। अत्रापि नकारस्य लोपः। Why? Because of the earlier सूत्रम् नकारस्य दंश संज स्वञ्जाम् इति सूत्रेण नकारलोपः। So अभिपूर्वक स्वजते स्वजते इति परिस्वङ्गार्थे अभिपूर्वक स्वजते इत्यस्य अभि इति इकारः इकार उपसर्ग निमित्तात् इकारात् सकारस्य सकारः अभिस्वजते
परिस्वजते अड्व्यवाये अपि अभ्यस्वजत पर्यस्वजत नकारलोपः इतः पूर्वसूत्रेणेव 64-65 सूत्रेण तद् दंश संज स्वञ्जाम् इति सनि सनि अपि उदाह्रियते अभि अभि प्लस स्वज अभि अभिषि वञ्चते परिषि वञ्चते इति रूपं भवति अभिपूर्वक स्वञ्जि धातोः अभिषिस्वञ्चते परिषिस्वञ्चते अत्र भेद इति शब्दीकरण निर्देशः द्विवादिगणे यद् सिद्ध्यति इति सिद्धु सम्राद्धौ इति अर्थे यत् सिद्धधातु वर्तते तद् द्विवादिगणे वर्तते तस्य निवृत्त्यर्थम् अत्र सेध इति शब्दीकरण निर्देशः कृतः देन् उपसर्गादित्युक्तम् उपसर्गनिमित्ताद् इकारात् इति अत्र सर्वत्र अपि उपसर्गनिमित्त इकारादेव सकारस्य सकारः कृतः अत्र उपसर्गः नास्ति तत्रापि इकारान्तत्वं भवति तत्र न भवति सकारस्य सकारादेशः उदाहरणं दधि सिञ्चति दधि इति इकारान्त दधि शब्दस्य नपुंसकलिङ्ग दधि शब्दस्य द्वितीय एकवचनं दधि सिञ्चति he just sprinkles the curds इत्यर्थः तत्र दधि इति उपसर्गः नास्ति इति कृत्वा अत्र इकारात् परस्य सकारस्य सकारो न भवति दधि सिञ्चति मधु सिञ्चति मधु इति अपि उकारान्त नपुंसकलिङ्गशब्दः अत्र मधु इति उपसर्गो नास्ति इति कृत्वा तस्मात् उकारात् सकारस्य सकारादेशो न भवति मधु सिञ्चति he sprinkles honey इत्यर्थः देन् अत्र एकः विशेषः निर्गताः सेचकाः अस्मात् देशात् इति अर्थे निस्सेचकः इति रूपम् अत्र नि इति इकारः वर्तते किन्तु अयं तिचोः उपसर्गः नास्ति निर्गतः इति गति गमिक्रियया निश्चित्यस्य उपसर्गस्य योगः न सिचिक्रियया तस्मात् अत्र निस्सेचकः इत्यत्र सकारस्य सकारो न भवति अभि तावकीयति इत्यत्रापि पुनोतेः नुल् तावकम् इच्छति इति सुप आत्मनः त्यचि त्यचिच इति ईत्वं तावकीय इति स्थिते उपसर्गेण योगः तावक शब्दात् ततः लट् तेन सत्वं न भवति अत्रापि उपसर्गः स्वावकीयति इति सम्प्रति अभेः उपसर्गसंज्ञा न कुनोतिं प्रति तेन न सत्वं भवति अभिसावयति इत्यत्र तु कुनोतिमेव प्रति क्रियायोगः न सावयितुं सावयितिं प्रति इति तत्वं भवत्येव so with this sutra we will come to the end of the present lesson with shanti mantra om sahana bhavatu sahanau bhunaktu सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ओम शांति शांति शांति